ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभम् निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तमा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारतीतीर्थविद्यारण्यमुनीश्वरो नत्वा श्रीभारतीतीर्थविद्यारण्यमुनीश्वरो अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पञ्चदशीं पञ्चदशीं कैवल्यपदसिद्धये कैवल्यपदसिद्धये प्रदीपप्रकरणम्। यथा चित्रपटे दृष्टम् अवस्थानां चतुष्टयम् यथा चित्रपटे चित्रपटे दृष्टम् दृष्टमवस्थानां अवस्थानां चतुष्टयम् चतुष्टयम् परमात्मनि विज्ञेयम् तथावस्था चतुष्टयम् परमात्मनि विज्ञेयं ज्ञेयं तथावस्था तथावस्था चतुष्टयम् चतुष्टयम् यथा धौतो घट्टितश्च लाञ्छितो रञ्जितः पटः यथा यथा दौतो धौतो घटितश्च घटितश्च लाञ्छितो लाञ्छितो रञ्जितः रञ्जितः पटः पटः निरन्तर्यामी सूत्रात्मा विराट्सात्मा तथेर्यते चिदन्तर्यामी चिदन्तर्यामि सूत्रात्मा सूत्रात्मा विराट्चात्मा विराट्सात्मा तथेर्यते तथैर्यते। दीपप्रकरणे
दीपदृष्टान्तेन आचार्यः विद्यारण्यमुनिः आत्मनः प्रतिपादनं करोति। चित्रपट दृष्टान्तः दृष्टान्तः चित्रपटः काष्ठान्तः परमात्मा। यथा चित्रपटे चित्रयुक्तपटः चित्रपटः मध्यमपदलोपि समासः। चित्रपटे यथा चतुष्पस्थानां चतुष्टयम् अवस्थाचतुष्टयं दृष्टं तथा परमात्मनि अपि विज्ञेयम्। तत्र परमात्मनि विषये अपि चतुष्टयम् अवस्थाचतुष्टयम् अस्ति इति विज्ञेयम्। चित्रपटे यत् चतुष्टयम् अवस्थाचतुष्टयं विद्यते तत् किम् इति पृच्छेत्। तत् द्वितीयश्लोके आचार्येण उक्तमस्ति। अस्माभिः दृष्टं यतोऽस्ति गौतः यः पटः ऊर्ध्वं गौतः भवति। गौतः इति इत्युक्ते शुद्धः पटः। तस्मिन् पटे कश्चित् दोषः नास्ति। प्रक्षालितः शुक्लवर्णः इति वक्तुं शक्यते। शुक्लवर्णपटः तत्र किमपि तत्र लिखितं न भवति। गौतः अनन्तरं गट्टितः पटः। द्वितीय अवस्था उत्तमावस्था गौतः, द्वितीय अवस्था गट्टितः। गट्टितः इति इत्युक्ते अन्नरसेन पटस्य किञ्चित् दृढं जायते, तदेव गट्टितः इति उक्तः गट्टितपटः। तृतीय अवस्था लाञ्छितः पटः। लाञ्छितः तत्र चित्रकारः किं करोति, रेखाचित्रं रचयति। भाग्यरेखाः चित्राणां यथा अस्माभिः चित्रे दृष्टं चित्राणां भाग्यरेखाः सन्ति किल। तत्र चित्रपटे भाग्यरेखान् रचयति चित्रकारः। लाञ्छितः इति तृतीय अवस्था। चतुर्थ अवस्था रञ्जिता। तत्र एव यस्मिन् चित्रे यस्मिन् पटे अथवा यस्य पटस्य लाञ्छितः कृतः तस्मिन् चित्रे चित्रकारः चित्रं रचयति इति। चतुष्टयम् अवस्थाचतुष्टयं यथा अस्ति तद्वत् एव चिति अपि आत्मनि अपि परमात्मनि अपि। चित् इति शुद्धचैतन्यं, चित् ब्रह्म, कूटस्थचैतन्यं, सप्तम अवस्था
तदेव स्वरूपम् अवस्था। तच्चैतन्यं मायायुक्तः यदा भवति तत् अन्तर्यामी भवति। तस्य एव नाम वेदान्तसारे अस्माभिः दृष्टम् ईश्वरः इति। सूक्ष्म कारणशरीराभिमानी आत्मा ईश्वरः अन्तर्यामी। अन्तः स्थित्वा भूतानि प्राणान् यमयति इति अन्तर्यामी। अन्तर्यामिन् नकारान्त शब्दः अन्तर्यामी अन्तर्यामिनौ अन्तर्यामिनः। सूक्ष्म शरीर अभिमानी आत्मा ब्रह्मसूत्रात्मा। यत् चैतन्यं पूर्वं शुद्धं भवति तदेव मायायुक्तः सन् सत् अन्तर्यामी भवति। अनन्तरं सूक्ष्म समष्टि सूक्ष्म शरीर दृष्ट्या तृतीय अवस्था सूत्रात्मा भवति। तदेव स्थूल समष्टि स्थूल शरीर दृष्ट्या विराट इति चतुष्टयम् अवस्था चतुष्टयम् भवति। यथा दृष्टान्ते अवस्था चतुष्टयम् दृश्यते तद्वत् परमात्मनि अपि अवस्था चतुष्टयम् दृश्यते। दृष्टान्तः दृष्टान्तः इत्युक्ते कः? तस्यापि एका परिभाषा अस्ति। तद्भिन्नत्वे सति तद्गत भूयो धर्मत्वं दृष्टान्तः। दृष्टः अन्तः येन तद्भिन्नत्वे सति दृष्टान्त दार्ष्टान्तयोः भिन्नत्वम् अस्ति। दृष्टान्तः न दार्ष्टान्तः न भवति चेत् दृष्टान्तः कथं भवति? दार्ष्टान्तः यः दृष्टान्तः तदा सः दार्ष्टान्तः भवति। अतः भिन्नः ते भिन्नौ दृष्टदार्ष्टान्तयोः भिन्नत्वम् अस्ति। अतः तद् भिन्नत्वे सति तद्गत भूयो धर्मत्वं दृष्टान्तः इत्युक्ते दृष्टान्तः कदा अस्माभिः प्रयुज्यते? यस्य वस्तुनः ज्ञानं वयं प्राप्तुम् इच्छामः तदेव साध्य। यस्य साध्यस्य ज्ञानं प्राप्तुम् इष्ट्वा तस्मात् भिन्नं वस्तु अन्यवस्तु किमपि भवतु तद्द्वारा ज्ञेयवस्तुनः ज्ञानं प्राप्तुम् उपकरोति तदेव दृष्टान्तः। तद्गत भूयो धर्मत्वं तस्मिन् इत्युक्ते तस्मिन् साध्ये तद्गत भूयो धर्मवत्वं तस्मिन् ये दार्ष्टान्ताः ये धर्माः सन्ति दार्ष्टान्ते तदेव साध्यं। तस्य ज्ञानं प्राप्तुम् एव वयं प्रयत्नं कुर्मः। तस्मिन् ये धर्माः सन्ति ते धर्माः अस्मिन् दृष्टान्ते अपि बहुशः भवेयुः। तद्गत भूयो धर्मवत्वम् सः एव दृष्टान्तः इति उच्यते। तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वं दृष्टान्तः। यस्य ज्ञेयस्य ये वस्तुनः ज्ञानं प्राप्तुं वयं तामहित सः दाष्टान्तः। ये धर्माः दाष्टान्ते वर्तन्ते
ते धर्माः दृष्टान्ते अपि बहुशः भूयः तद्गत भूयो धर्मवत्वं भूयः भवेयुः अत एव दृष्टान्तः दृष्टान्तः सः भवति यः साध्यात् भिन्नः अस्ति परन्तु साध्यस्य बहवः धर्माः तस्मिन् विद्यन्ते सः एव दृष्टान्तः यस्य साध्यस्य ज्ञानं प्राप्तुं वयं प्रयत्नं कुर्मः तस्य धर्माः भूयः दृष्टान्ते विद्यन्ते सः एव दृष्टान्तः तद्भिन्नत्वे सति being different from that तद्गत भूयो धर्मवत्वं possessing many qualities of that thing which about which we attempt to know through an example, Drishtanta. The qualities which are present in the Dashtanta, that is a Sadhya, that is the Lakshya. Those qualities, Dharma, in Drishtanta, it would be present. Like the 4 stages is present in Atma, Paramatma to become this Jagat. Similarly, the 4 stages, that is the Dharma qualities, that they are not identical. If Drishtanta, Dashtanta are identical, then it is not a Drishtanta. With the help of a Drishtanta, we understand the Dashtanta. Drishtanta helps in grasping the Dashtanta, the Vishaya, the Lakshya easily. So that it helps. So therefore, in Drishtanta, therefore we cannot say that everything which is in Drishtanta must be present in Dashtanta. We cannot have a Drishtanta which is exactly like Dashtanta. In the case of Atma, Paramatma, we cannot have, because Atma Ekaha, Brahma Ekam, Tasya Brahmanaha Sadrishyatvam Anyavastu Nasti. Sadrishya Anyavastu Nasti. Vartate chet tat dvitiyam Brahma bhavati. Ataha Brahmanaha Sadrishya Anya Brahma Nasti. Ataha दृष्टान्ते यतोपि कोऽपि दृष्टान्तः भवतु तत्र सः दृष्टान्तः पूर्णतया न भवति. Any drishtanta will have some limitation with regard to Atma, because Atma Paramatma is only one. For understanding, we can compare with the Dashtanta. But a Dashtanta exactly like Drishtanta can, in the case of Atma, cannot be. Therefore, we cannot stretch the example too much. Like Vishwam Darpana Drishyamana Nagari Tulyam, that Drishtanta Darpana Drishyamana Nagari, there the Drishtanta Acharya has given to present the Mithyatvam of the Darpana Drishyamana Nagari, not the Nagari which is outside. That is not the part of the exam. Darpana is Satyam, the reflection of the Nagari in the mirror is Mithya.
Without the mirror, Nagari cannot be there. That is the Drishtanta. That much only should be taken. That is Drishtanta. अत्रापि दृष्टान्तः दृष्टान्ते साध्यः अत्र साध्यः परमात्मा परमात्मा चेतनः चित्रपटः जडः परमात्मा तदेव साध्यः परमात्मा चेतनः परमात्मनः चेतनत्वम् अस्ति चेतनात्मकं परमात्मा आत्मा दृष्टान्तः चित्रपटः चित्रपटः जडः अतः चित्रपटः परमात्मनः भिन्नः अस्ति तद्भिन्नत्वे सति तद्गतभूयो धर्मवत्वम् तथा परमात्मनः चतस्रः अवस्था सन्ति अवस्था चतुष्टयम् अस्ति तथा चित्रपटस्य अपि अवस्थाः चतस्रः अवस्थाः सन्ति तद्भूयो धर्मवत्वम् यथा परमात्मा जगतः आधारः भवति तथा चित्रपटः अपि चित्राणाम् आधारः आधारत्वम् स्टेटस ऑफ बीइंग द आधार सत्यत्वम् अत्र अवस्था चतुष्टयम् चतस्रः अवस्थाः तथा आधारत्वम् इति धर्माः चित्रपटे दृश्यन्ते तद्गतभूयो धर्मवत्वम् अतः चित्रपटः दृष्टान्तः यदि दृष्टान्तः साध्यात् साध्यात् अभिन्नः तर्हि सः दृष्टान्तः न भवति यथा अग्निः अग्नेः दृष्टान्तः इति वक्तुं न शक्यते Agni is the example for the Agni. We cannot say Agni is Agni. अतः साध्यः अग्नि दृष्टान्तः अपि अग्नि दाष्टान्तः अपि अग्निः अग्निः दृष्टान्तः अपि अग्निः तर्हि अग्निः दृष्टान्तः इति वक्तुं न शक्यते अतः भिन्नत्वम् अभिन्नः अभिन्ने सति दृष्टान्तः न भवति अतः भिन्नत्वं तद्भिन्नत्वं तद्भिन्नत्वे सति तद्गतभूयो धर्मवत्वम् दृष्टान्तः इति परिभाषा अतः तद्भिन्नत्वम् आवश्यकम् यदि दृष्टान्तः साध्यात् सर्वथा भिन्नः तर्हि किमपि साम्यं नास्ति तर्हि दृष्टान्तः इति वक्तुं न शक्यते यथा अग्नेः जलं दृष्टान्तः वक्तुं शक्यते वा न अग्नेः धर्मः उष्णत्वं जलस्य शैत्यम् अतः सर्वथा भिन्नः अतः कथं जलं दृष्टान्तः भवति अग्नेः न भवति अतः सर्वथा भिन्नः चेत् दृष्टान्तः न भवति अभिन्नः चेत् अपि दृष्टान्तः न भवति अतः एव उक्तं भूयो धर्मवत्वम् बहवः धर्माः दृष्टान्ते अपि सन्ति चेत् सः दृष्टान्तः भवति ये धर्माः दाष्टान्ते धर्माः बहवः ये धर्माः दाष्टान्ते दृश्यते तद्वत् दृष्टान्ते अपि ते धर्माः दृश्यन्ते अतः अत्र दृष्टान्तः चित्रपटदृष्टान्तः तत्र चतुष्टयम् अवस्था चतुष्टयम् यथा अस्ति यथा चित्रपटः आधारः भवति चित्रस्य तद्वत् दाष्टान्ते परमात्मनः अपि अवस्था चतुष्टयम् अस्ति परमात्मा जगतः आधारः भवति अतः अवस्था चतुष्टयम् आधारत्वम् इति द्वौ धर्मौ स्तः तेन दृष्टान्तः चित्रपटः दृष्टान्तः भवति
एतावत् पर्यन्तं गतवर्गे अस्माभिः दृष्टम्। इदानीं तृतीयश्लोकः। स्वतः शुभ्रोऽत्रधोतस्याद्घट्टितो न विलेपनात्। शतशुद्धोत्रदो स्यात्तटीतो न विलेपनात्। मष्याकारैर्लाञ्छितस्याद्रञ्जितो वर्णपूरणात्। स्याद्रञ्जितो लाञ्छितः वर्णपू स्यात् रञ्जितो वर्णपूरणात्। Not difficult to read. स्वतः शुभ्रोऽत्र तोतस्याद्घट्टितोऽन्न विलेपना नश्याकारे लाञ्छितस्य रञ्जितो वर्णपूरणा. This is an understood meter. स्वतः शुभ्रः शुभ्रः शुक्लः शुद्धः इत्यर्थः। शुभ्रः शुभ्रः प्लस अत्र शुभ्रो शुभ्रोऽत्र स्वतः शुभ्रोऽत्र भौतः स्यात् लिङ्ग्लक्रास् अस्दातो स्यात् स्यातां स्युः स्यात् गट्टितः अन्नविलेपनात् गट्टितः गट्टितोऽन्न विलेपनात्। मषि मष्याकारैः मष्याः आकारः मषि मष्याकारैः लाञ्छितः स्यात् रञ्जितः वर्णपूरणात्। दृष्टान्तः चित्रपटः तस्य यद् अवस्थाचतुष्टयं वर्तते तस्य वर्णनम् आचार्येण क्रियते। अत्र चित्रपटे स्वतः शुभ्रः यः अस्ति शुभ्रः शुभ्रः दौतः पटः सः दौतः अत्र इति इत्युक्ते अस्मिन् चित्रपटे दौतः स्यात् शुभ्रः दौतः स्यात् शुद्धः दौतः क्लीन क्लॉथ। This चित्रपटा this picture this चित्रपटा as a clean pure white cloth. Nothing is written, clean washed, no markings. अवस्था चतुष्टयस्य प्रथम अवस्था गौतः पटः स्यात्। अन्नविलेपनात् सः घटः सः पटः क्षम्यतां सः पटः गट्टितः स्यात्। अन्नविलेपनात् यः पटः गौतः अन्नविलेपनात् गट्टितः भवति स्यात्। सः एव पटः मष्याकारैः लाञ्छितः पटः भवति। चतुर्थ अवस्थासु सः एव पटः वर्णपूरणात् रञ्जितः पटः भवति। अतः अस्मिन् श्लोके चित्रपटस्य अवस्था चतुष्टयं वर्णितमस्ति। स्वतः शुभ्रः यः पटः स्वतः स्वभावतः श्वेतवर्णः शुक्लः निर्मलः निर्दोषः अस्ति सः दौतः इति उच्यते। यदा दौतः शुद्धः तद्वत् दाष्टान्ते ब्रह्मचैतन्यं कूटस्थचैतन्यं सदा सर्वथा निर्गुणः विकाररहितः भवति। शुभ्रः क्लीन शुद्ध चैतन्यम्। अतः दौत पटः
कूटस्थ चैतन्यस्य प्रतीकः symbolizes कूटस्थ चैतन्य परम चैतन्यम शुद्ध चैतन्यम प्रथमावस्था द्वितीया अवस्था अन्न विलेपनात् अन्नरसेन यस्मिन् शुभ्रपटे लेपनं क्रियते अन्नरसेन अन्नविलेपनात् लेपनं क्रियते सः पटः दृढः भवति गट्टितः पटः इति उच्यते पटः गट्टितः भवति स्टिफन् दाष्टान्ते द्वितीय अवस्था अंतर्यामी अंतर्यामिनः ईश्वरस्य प्रतीकः भवति गठितः दाष्टान्ते ईश्वरस्य अंतर्यामिनः प्रतीकः भवति माया रूपिणः अन्नरसेन लेपनं भवति यथा अन्नरसेन धौतः पटः गठितः भवति तद्वत् मायया लेपनं ब्रह्मणः लेपनं सः अन्नेन अन्नरसेन पटः गठितः भवति तद्वत् मायया ब्रह्म लेपनं भवति इव तद्वत् इत्युक्ते जगत्सृष्टेः आधारः भवति ब्रह्म जगत्सृष्टेः आधारं भवति यथा दृष्टान्ते अन्नविलेपनात् पटः गठितः भवति आधारः भवति चित्रस्य कृते तद्वत् जगत्सृष्टेः आधारं भवति ब्रह्म तृतीयावस्था लाञ्छितः पश्याकारैः अशी इति युक्ते अशी पश्याकारैः पटस्य उपरि चित्रकारः किं करोति चित्रकारः रेखाः रचयति तेन पटः लाञ्छितः इति उच्यते पटः लाञ्छितपटः भवति painter draws here an outline within that line there is that area is going to be the paint अतः लाञ्छितः दाष्टान्ते कस्य प्रतीकः भवति हिरण्यगर्भस्य सूत्रात्मनः जगत् सूक्ष्मरूपेण भवति तदेव रेखा outline so it is a blueprint it's not yet made but yeah सूक्ष्मरूपेण रेखा मात्रेण सूक्ष्मरूपेण जगत् सूक्ष्मरूपेण प्रकटीभवति तृतीय अवस्थायां दाष्टान्ते चतुर्थ अवस्था अंतिम अवस्था वर्णपूरणात् यदा वर्णाः पूर्यन्ते यदा चित्रकारेण लाञ्छितपटे विविधाः वर्णाः पूर्यन्ते तदा सः पटः रञ्जितः भवति चित्रस्य पूर्णत्वं चित्रकारः चित्रं सृष्ट्वा रचयित्वा चित्रस्य अन्तिम अवस्थायां चित्रस्य पूर्णत्वं भवति तद्वदेव दाष्टान्ते कस्य प्रतीकः भवति विराट् ब्रह्मणः विराट् स्वरूपस्य प्रतीकः विराट् इत्युक्ते स्थूल शरीर अभिमानी
स्थूल यदा स्थूलं भवति तदा एव द्रष्टुं शक्यते, तदा एव द्रष्टुं शक्यते, स्प्रष्टुं शक्यते, घ्रातुं शक्यते। शब्दस्पर्श रूपरसगन्धे गन्धाः वर्तन्ते। इन्द्रियाणामपि इन्द्रियाः अपि वर्तन्ते। अतः इन्द्रियविषयाणां ज्ञानं भवति, व्यवहारः भवति। तदेव स्थूलजगत्। अतः विराट् दि चतुर्थवस्थायां स्थूलजगत् नामरूपादिभिः व्यक्तं भवति। यथा वर्णैः चित्रकारः चित्रं पूरयन्ति, तथा तदेव अन्तिम अवस्था। तद्वत् तत्रापि दाष्टान्ते अपि इदं स्थूलं जगत् नामरूपादिभिः अभिव्यक्तं भवति। यथा दाष्टान्ते तद्वत् यथा दृष्टान्ते तद्वत् दाष्टान्ते अपि अवस्थाचतुष्टयम्। अत्र द्रष्टुं शक्यते आचार्यः स्वतः इति पदं प्रयुज्यते। स्वतः इति युक्ते स्वभावः स्वतम् इति पदं प्रयुज्य आचार्यः सूचयति यत् यथा वस्त्रस्य स्वाभाविकं रूपं शुभ्रत्वं, वस्त्रः शुभ्रः शुक्लः प्योर्, तथा एव वस्त्रः शुभ्रः एव, किन्तु तस्मिन् वस्त्रे या अवस्थाः भवन्ति ते आगन्तुकाः तेषाम् आधाररूपेण वस्त्रमस्ति, पटः अस्ति। अतः पटः स्वतः इति पदेन तथा एव आत्मनः स्वाभाविकरूपं शुद्धचैतन्यम्। आत्मनः स्वाभाविकरूपं शुद्धं चैतन्यम् तस्य उपरि एव जगत् कल्पितं भवति। यथा चित्रं कल्पितं पटस्य उपरि, तद्वत् ब्रह्मणि एव जगत् कल्प्यते। ब्रह्मणि एव इदं जगत् कल्प्यते। अध्यारोपः चित्रपटः एव अस्ति, तस्मिन्नेव वर्णानां तस्मिन्नेव वर्णानां कल्पनं भवति। तद्वतेव दाष्टान्ते ब्रह्म एव अस्ति, तस्मिन् ब्रह्मणि एव इदं नामरूपात्मकं जगत् कल्प्यते। अतः इदं जगत् चित्रमिव वर्तते। वर्णपूर्णात् यथा पटः रञ्जितः भवति, तद्वत् नामरूपात्मकमिदं जगत्, स्थूलजगत् ब्रह्मणि वर्तते इति आचार्येण अत्र उक्तम्। टीकाकारः किं वदति पश्यामः। दृष्टान्तस्थितानाम् अवस्थानां स्वरूपं क्रमेण व्युत्पादयति। Muni presents in order the swarupa, the nature of the avasthas which are present in the drishtanta. Order vyutpadayati pratipadayati swataha iti. Atra asvastasu madhye dravyantara sambandham vina शुभ्रः धोतः इति उच्यते। मध्ये स्वतः द्रव्यांतर संबंधं विना शुभ्रः धौतः इति उच्यते। अन्नेन लिप्तः घटितः मशीमयैः आकारैः युक्तः लाञ्छितः यथा योग्यं वर्णैः पूरितः रञ्जितः स्यात्।
अस्मिन् श्लोके दृष्टान्तस्य एव वर्णनं क्रियते दृष्टान्तः अग्रिमश्लोके दृष्टान्तस्य वर्णनं तत्र उक्ते उक्तमस्ति अवस्थासु आसु अवस्थासु आस्वस्थासु अवस्थासु सन्धिविच्छेदं कृत्वा आसु अवस्थासु in those अवस्थास stages आसु इदं शब्दस्य सप्तमी बहुवचन अवस्थासु आसु अवस्थासु in these stages आसु अवस्थासु मध्ये स्वतः द्रव्यांतरं संबंधं विना without any other sambandha to other dravyas like anarasa or the paint. Pataha is Shubraha, Dautaha iti uchyate. What is Dautaha is Swataha Shubraha is said. Vyantaram, the Vyantara Sambandhamena Yaha Pataha Vartate Swataha Saha Shubraha Dautaha iti. Annarasena Liptaha Pataha Gatitaha Bhavati. When it is Liptaha, Lipdatu, pain. Here it is not pain. Annarasena, it is dipped, it is starched with anarasa. Starched pata. Mashimaihi, Mashyakareki, Yuktah Lanchitaha. Yata Yogyam, then the pata is filled with colors. Varnehi Puritaha, Vanditaha Sya. Chitrakara, it paints a picture, your beautiful picture. And in that picture, different things are there. So he paints with different colors. Human beings, animals, birds, mountains, rivers. So many beautiful natural scenes. Painting appropriately with their colors. The present, that brings some reality. Yata yogyam, yogyam anatikramya varnaihi taha yaha gataha lanchitaha saha idanim ranjitaha bhavati. Kutva अग्रिमश्लोके दाष्टान्तस्य अवस्थाचतुष्टयम् उच्यते. Fourth shloka, Acharya presents the अवस्थाचतुष्टयम् of the दाष्टान्ता. Let us read. स्वतश्चिदन्तर्यामी तु मायावी सूक्ष्मसृष्टितः स्वतश्चित् स्वतश्चिदन्तर्यामी अन्तर्यामी माया सूक्ष्मसृष्टितः सूत्रात्मा स्थूलसृष्ट्यैव विराडित्युच्यते परः सूत्रात्मा सूत्रात्मा स्थूलसृष्ट्यैव सृष्ट्यैव विराडित्युच्यते विराडित्युच्यते परः स्वतः चित् अंतर्यामी can connect paraha and swataha. That would be proper. Paraha swataha to chit. When antaryami, mayavi antaryami. Yaha, sandhi vichedam kurma. Swataha chit. Antaryami. Antaryamin शब्दस्य प्रथमा एकवचनम् अंतर्यमिता करिन् करिनो करिणः तद्वत् अंतर्यामी अंतर्यामिनो अंतर्यामिनः मायावी सूक्ष्मसृष्टितः सूत्रात्मा स्थूलसृष्ट्या एव विराट् इति उच्यते. कः परः स्वतः चित्. अतः परः स्वतः तु चित्. यत् चित् सः स्वतः परः.
यथा एकस्मिन् चित्रे चतस्रः अवस्थाः सन्ति तद्वत् परमात्मनः अपि चत्वारि रूपाणि चतस्रः अवस्थाः सन्ति इति आचार्यः अत्र बोधयति। स्वतः शुभ्रः धौतः इति उक्तं दृष्टान्ते स्वतः शुभ्रः गतश्लोके तृतीयश्लोके। यथा पटः आदौ शुद्धः श्वेतवर्णः भवति, धौतः किमपि तत्र न लिखितम्। अत्र दृष्टान्ते स्वतः चित् चित् चैतन्यम् चित् चैतन्यं स्वतः चित् चैतन्यं शुभ्रः शुक्लः प्योर् अंतर्यामी भवति मायावी अंतर्यामी। यथा पटः शुद्धः भवति तद्वत् चित् चैतन्यं कूटस्थ चैतन्यम् इत्युक्ते निर्गुण ब्रह्म इत्यर्थः। मायारहितं ब्रह्म शुद्धं भवति। यथा चित्रः यथा पटः शुद्धः बलरहितः इत्यर्थः। तद्वत् मायारहितं ब्रह्म तत्र रहित विना तदेव दृष्टान्तः। यथा पटः मलरहितः पटः शुद्धः भवति तद्वत् माया रहितं भवति, मायारहितः भवति परमात्मा, मायारहितं भवति ब्रह्म शुद्धचैतन्यं निर्गुणम् इति। स्वतः चित् सदैव परः, अतः परः चित् परः प्योर् परः। इट इज दिस परः परब्रह्म स्वतः परब्रह्म चित् चैतन्यं तदेव ब्रह्म which is परम् इति। अंतर्यामी मायावी। दृष्टान्ते द्वितीय अवस्था घटितः पटः अन्न विलेपितः पटः। यथा अन्नेन विलेपितः भवति पटः तथा अत्र मायया उपगितं ब्रह्म ईश्वरः अंतर्यामी इति उच्यते। मायावी इति। माया तु प्रकृतिं विद्या मायिनं तु महेश्वरम्। ईश्वरादीना माया, अतः मायावी अंतर्यामी मायावी अंतर्यामिन्। अन्तः तिष्ठन् यमयति इति अंतर्यामी, वन हू कंट्रोल्स एवरीथिंग। रामयन् सर्वभूतानि हृद्देशे तिष्ठति यथा गीतायां भगवता उक्तम्। इस ईश्वर मायावी। रामयन् सर्वभूतानि, like the machine operates, is the operator, he operates all the beings. Yamayati, therefore Mayavi, Ishvaraha idani Mayavi bhavati. Mayavi, one who has Maya, Maya asya asti iti Mayavin. Mayaviniti. Maya sagitam Brahma Mayavi bhavati. Maya ragitam Brahma Shuddha Chaitanyam Swachit iti. माया रहितं चित् माया सहितं अंतर्यामी। द्वितीय अवस्था। तृतीय अवस्था भवति सूक्ष्म सृष्ट्या तस्ल प्रत्ययः सूक्ष्म सृष्ट्या सः सूत्रात्मा भवति। सूत्रात्मा हिरण्यगर्भः
सूक्ष्म प्रपंच शरीर अभिमानी सूत्रे मणिगणा इव, like why it is called sutra. The sutra, it covers every bead of a mala. Similarly, it pervades everything, pervasion, anusyutaha. सूत्रवत् सूत्रात्मा हिरण्यगर्भः, हिरण्यगर्भः इति अन्यनाम। यथा दृष्टान्ते पटः लाञ्छितः भवति, मष्या मष्याकारैः लिखितं, मष्या आलिखितं चित्रं लाञ्छितः भवति, तद्वत् सूक्ष्म प्रपंच अभिमानी परमात्मा हिरण्यगर्भः इति उच्यते। When outline is made in the pata, it is ready for drawing. Similarly, Sukshma Prapanch Abhimani Atma Paramatma Hiranyagarbha ready for creation. It is Sukshma, it is going to manifest. It is ready for manifestation. Tapasa chiyate brahma tato namabhijayate annat prabhamanassatyam loka karma suchamritam Tavandaka Punashadi Drishta. Drishti. Stages of creation given. Here it is the third stage, Sukshma Prapancha Srishti. Saha Paramatma Sukshma Srishtya Putratma iti uchyate Hiranyagarbhaha Hiranyam Jnanam Garbe Yasya Saha Sarvajnaha Ishvaraha, who has got knowledge of everything, omniscient, all knowledge. Therefore, is going to manifest. Then, Stula Srishtya Virat iti uchyate Saha Paraha. To every word you have to connect paraha. Yaha paraha saha antaryami bhavati, mayaya antaryami bhavati. Saha yaha paraha saha sukshma srishtya sutratma bhavati. Saha eva paraha stula srishtya virat iti uchyate. Yata chitram varnaihi puritam bhavati tata eva stula prapancha bhimani paramatma iti uchyate. Pataha ranjitaha pataha bhavati. तद्वत् परमात्मा विराट इति उच्यते। इत्युक्ते इदं जगत् जगतः जगतः आविर्भवति। स्थूलजगत् दृश्यते, विराट इति उच्यते। विराट एतेन आचार्यः किं दर्शयति? यथा एकः एव पटः अवस्थाभेदेन चतुर्धा भासते, चतुर्धा इव दृश्यते, तथा एव एकम् एव ब्रह्म, तत् ब्रह्म विद्या माया कार्यभेदेन चतुर्धा दृश्यते, चतुर्धा व्यवह्रियते। किन्तु किम् अस्ति? वस्तुतः ब्रह्म एव अस्ति। यथा दृष्टान्ते पटः एव अस्ति, तद्वत् दाष्टान्ते ब्रह्म एव अस्ति। वर्णाः तु आगन्तुकाः पटे, तद्वत् नामरूपाणि आगन्तुकानि, किन्तु ब्रह्म एव अस्ति, ब्रह्म सत्यम्। नामरूपादयः मिथ्या इति। अविद्याकार्यम् एतत् नामरूपम् अविद्याकार्यम्। विद्या मायाकार्येण चतुर्धा ब्रह्म चतुर्धा व्यवह्रियते, चतुर्धा दृश्यते, किन्तु ब्रह्म एकमेव स्वतः चित्, शुद्धं चित् चैतन्यम्। अतः सः तत् चित् परः इति उच्यते। परः सः निर्गुण परमात्मा, परः परं। टीका दाष्टान्तिके, in the dashtanta taha vyutpadayati.
ताः काः अवस्थाः. The 4 stages. अवस्थाः व्युत्पादयति आचार्य presents. उत्पादनं करोति स्वतः इति. परः परमात्मा माया तत्कार्य रहितः इति चित् इति उच्यते. माया रहितं ब्रह्म, मायायाः कार्यं रहितं चित्. माया कार्यरहितं ब्रह्म चित् इति उच्यते. परः परमात्मा इति, सः एव परमात्मा. माया योगात् association with माया रहितं तत् चित् अंतर्यामी भवति. अंतर्यामी इत्युक्ते अपञ्चीकृत भूतकार्य अंतर्यामी, तद्वत् अंतर्यामी. देन् सूक्ष्म अपञ्चीकृत भूतकार्य समष्टि सूक्ष्म शरीर योगात् सूत्रात्मा. Panchīkrita has not happened. The compounding of elements, grossification process. Panchīkrita, Bhuta Karya, Samashti Sukshma Sharira Yoga. There is no grossification. It means it is not Stula, still it is Sukshma. That is Sukshma. The Sukshma word is qualified by these words. Apanchīkrita Bhuta Karya, Sukshma, that is Samashti total. Then only Sutratma. If it is individual, cannot be Hiranyagarbha. Is Alpagyaha. It cannot be Sutratma. Sutratma word given to the total. The Chaitanyam associated with the total Sukshma Sharira, subtle bodies. So Apanchīkrita Bhutakarya Samashti Sukshma Sharira Yogat Sambandhat Sutratma Paramatma Sutratma iti uchyate. When the Apanchīkrita Bhutani Bhavanti. Panchīkrita Bhutakarya Samashti Stula Sharira Upadi Yogat Samashti Stula Shariram. This is Jagat is the Samashti is the Shariram Stula Shariram of Ishvara. Taha Stula Sharira Upadi, that is Upadi for Ishvara Yoga Sambandhat Taha Virat iti uchyate. Is called Virat. So Virat, therefore Chit, Antaryami, Sutratma, Virat. Stula Samashti Sharira Drishtya. Stula Samashti Drishtya Virat. Sukshma Samashti Sharira Drishtya Sutratma. Tadvat Karana Sharira Samashti Karana Sharira Drishtya Antaryami. Maya Ragitam Upadi Ragitam Brahma Chit. It is that Samashti. Similarly, in the Vyashti, it would be, it is Turiyam Shuddha Chaitanya Karanash Prapancha Abhimani Vyashti Karana Sharira Abhimani Atma Prajnaha Sukshma Vyashti Sharira Abhimani Atma Tejasaha Stula Vyashti Sharira Abhimani Atma Vishvaha. That is from the standpoint of the individual. We have seen in Vedanta Saram. So here talking about Brahma, total, Ishvara. So therefore, these 4 stages. 4 stages are the seen. Then in the next shloka. Brahmadhyastamba paryanta praninotra jada api. Brahmadhyastambhaparyanta api Uttamadhama bhavena vartante patachitravat. Uttamadhavena vartante patachitravat.
ब्रह्माद्याः स्तंभपर्यन्ताः, स्टार्टिंग फ्रॉम ब्रह्माजी अप टू स्तंभपर्यन्ताः प्राणिनः, अत्र प्राणिनः जडा अपि दृश्यन्ते। अस्मिन् ब्रह्म जगति ब्रह्मा, सः ब्रह्मा इति ब्रह्माजी, ब्रह्माद्याः चतुर्मुख ब्रह्मा सृष्टिकर्ता आरभ्य ब्रह्माद्या स्तंभपर्यन्तं तृण पर्यन्तं सर्वे अंतर्भवति अस्मिन् जगति। अस्मिन् जगति प्राणिनः, प्राणिनः जडा, जडाः, प्राणिनः चेतन, चेतन प्राणिनः, अचेतन जड़ पदार्थाः। तथा चेतन प्राणिनः मनुष्यः, पशु पक्ष्यादयः सन्ति, ते जड़ पदार्थाः अपि, वृक्षः, पर्वतः, शिला इत्यादयः सर्वेषाम् अत्र उपादानं कृतं, ते सन्ति, जडाः प्राणिनः सन्ति। तत्र तारतम्यम् अस्ति। उत्तम अधम भावेन तथा जगति दृश्यते तद्वत् चित्रे अपि उत्तम अधम भावेन वर्तन्ते। चित्रपटवत् अत्र यथा चित्रपटे वर्तते तद्वत् अत्रापि उत्तम अधम भावेन। उत्तम अधम भावेन इति किम्? अत्र जगति दृश्यते केचन ज्ञानिनः सन्ति, केचन अज्ञानिनः, केचन सुखिनः, केचन दुःखिनः, चेतनः चेतनाः अचेतनाः, चेतन वस्तूनि अचेतन वस्तूनि दृश्यन्ते वर्तन्ते चित्रपटवत्। चित्रे चित्रपटे चित्रे द्रष्टुं शक्यते केचन अंशाः उत्तमाः। यथा चित्रे राजा अस्ति, उत्तमः राज्ञः चित्रं। तत्र पशुपक्ष्यादि सन्ति, अधमाः, ते अपि सन्ति चित्रपटे। यथा चित्रपटे ते सन्ति तद्वत् जगति अपि उत्तम अधम इति भेदाः दृश्यन्ते चित्रपटवत्। चित्रपटे चित्रकारः भेदः यथा प्रतीयते तद्वत् जगति अपि भेदः दृश्यते, किन्तु चैतन्यम् एकमेव। यत् आधाररूपेण वर्तते तत् चैतन्यमेव। यथा चित्रपटे पटः आधारः भवति, तस्मिन्नेव तस्मिन्नेव चित्रकारः राजानां चित्रं, पशुपक्ष्यादीनाम् अपि चित्रं रचयति, किन्तु पटः एव आधारः भवति। तद्वत् जगति अपि भेदाः सन्ति, उत्तमः अधमः इति, किन्तु तेषाम् आधाररूपेण चैतन्यमेव अस्ति इति उत्तम अधमभावेन वर्तन्ते इति तारतम्यं वर्तते। सृष्ट्यां सृष्टौ तारतम्यं दृश्यते। यथा चित्रपटे दृश्यते भेदाः तद्वत् जगति अपि, सृष्टजगति अपि दृश्यते इति आचार्यो वदति। इदानीं तत् समापयामः। We will see the next class. Continue. Start here. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्रीगुरुभ्यो हरिः ॐ। धन्यवादः। धन्यवादः। धन्यवाद गुरुजी। धन्यवाद गुरुजी। धन्यवाद शरणजी।